ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। इदानीम् अथ शब्दानुशासनम् इति महाभाष्ये पस्पशान्निके यद् विवृतम् एतावत् पर्यन्तम् इदानीं वयं दृष्टवन्तः इदं पुण्यमिदं पापम् एतत् 41-42 पर्यन्तम् अस्माभिः यत् चिन्तितं तद् वस्तुतः तस्मादकृतकं शास्त्रं स्मृतिं च सनिबन्धनाम् आश्रित्य आरभ्य शिष्टैः शब्दानाम् अनुशासनम् इति पर्यन्तम् इदानीं 43 पर्यन्तं याः कारिकाः सन्ति वस्तुतः एतस्य वाक्यपदीयस्य निर्माणस्य प्रयोजनं वाक्यपदीयरचनायाः प्रयोजनम् अथवा अथ शब्दानुशासनम् इति विषयस्य विस्तृतं विवरणम् आसीत् एतावत् पर्यन्तम्। वस्तुतः वाक्यपदीयस्य विषयः इदानीम् आरम्भः भवति इतः एतावत् पर्यन्तं तस्य आमुखरूपेण अथ शब्दानुशासनम् इत्यस्य विवरणम् इदानीं पर्यन्तं कृतम्। तदनन्तरम् अग्रे वाक्यपदीयस्य मूलं चर्चाविषयं वक्तुम् आरभते। तत्र एवमस्ति इतः आरभ्य इदानीम् एतत् 44 तः आरभ्य 50 पर्यन्तं 50तमकारिकापर्यन्तं शब्दस्य द्वौ भेदौ इति विषयम् अधिकृत्य चर्चा भवति। शब्दस्य द्वौ भेदौ इति विषयम् अधिकृत्य अर्थात् स्फोटः अनन्तरं वैखरी ध्वनि तस्य कार्यकारणसम्बन्धः इत्यादि विषये तत्र चर्चा भवति। 7 कारिकाः सन्ति। तत्र एवमस्ति लोके इदानीम् अत्र किञ्चित् पश्यामः वयं लोके नदी घोष तन्त्री शब्द काकवाशितादौ व्यवहर्तृषु पदार्थबोधकत्वेन प्रसिद्धे श्रोत्रेन्द्रियग्राह्ये ध्वनौ च शब्दप्रयोगात् शब्दस्य सामान्यशब्दतया प्रकरणादिकं विना विशेषे अवस्थान असंभवेन शब्दानुशासने अस्मिन् शास्त्रे नदी घोषादीनामपि अनुशासन प्रसंग इति इदानीम् अनुशासनकर्मीभूतं तपरसूत्रभाष्यादौ उक्तं ध्वनि व्यङ्ग्यं शब्दविशेषम् अभिधातुम् आह। वस्तुतः कस्य शब्दस्य विषये अत्र प्रतिपादनम् इति संशयः अथवा संशयः भवितुमर्हति। लोके नदी घोषतन्त्री शब्द नद्याः घोषः ध्वनिः तन्त्री शब्दः काकानां रवः काकवाशितम् इति उच्यते।
सर्वत्र व्यवहर्तॄणां पदार्थबोधकत्वेन प्रसिद्धे श्रोत्राद्यग्राह्ये ध्वनौ च अपरं तु पदार्थबोधकत्वेन प्रसिद्धे श्रोत्रेन्द्रियग्राह्ये ध्वनौ च ध्वनि एतत् सर्वं शब्द इत्युच्यते। सर्वस्य शब्द इत्येव व्यवहारः। नद्याः अपि शब्दः इत्येव वदति। तन्द्री ध्वनिः यद् भवति तन्द्रीणां शब्दः इत्येव उच्यते। काकानां रवः सोऽपि शब्दः। व्यवहर्तृषु पदार्थबोधकत्वेन प्रसिद्धे श्रोत्रन्द्रियग्राह्ये ध्वनौ च शब्द शब्दप्रयोगात् शब्द इति शब्दप्रयोगात् इत्यर्थः। शब्द इति उच्यते। तेन कारणेन शब्द इति शब्दस्य प्रयोगः क्रियते। तदेव शब्द शब्दप्रयोगात्। शब्द इति अर्थः एव शब्दप्रयोगः भवति। सर्वेषाम् अर्थानां कृते एकस्यैव शब्दस्य प्रयोगः भवति चेत् प्रकरणादिकं विना विशेषे अवस्थानासम्भवेन वयं जानीमः। यदा अस्माकं साहित्यशास्त्रे वयं यदा पठामः तत्र उच्यते न, तत्र एवमस्ति, एक एव शब्दः अस्ति, भिन्न भिन्न अर्थे प्रचलति, भिन्न भिन्न अर्थे तस्य प्रयोगः भवति, तर्हि कस्मिन् सन्दर्भे कः अर्थः प्रयुज्यते इति कथम् अवगन्तुं शक्यते? तदर्थं तत्र तत्र एवमस्ति खलु, संयोगो विप्रयोगस्य साहचर्यं विरोधिता इति अस्ति। यदा यदा तत्र रामलक्ष्मणौ इत्युक्तं, रामलक्ष्मणौ इत्युक्ते रामस्य तत्र लक्ष्मणस्य साहचर्येण रामः इति श्रीरामः इत्यर्थः। एवं मानय इत्यर्थः। युद्धक्षेत्रे सैन्धवमानय इत्युक्ते अश्वमानय इत्यर्थः। एवं प्रकरणादिकं दृष्ट्वा अर्थः स्वीकर्तव्यः भवति। तर्हि अत्रापि शब्दः इति शब्देन शब्दस्य प्रकरणादिकं दृष्ट्वा अस्माभिः अर्थम् अवस्था तदेव प्रकरणादिकं विना विशेषे अवस्थान असम्भवेन विशेषार्थग्रहणं न भवति। अर्थात् शब्दः इति भवन्तः अत्र यदुच्यते, भवद्भिः यदुच्यते तत् कस्य शब्दस्य विषये वदति इति वयं कथम् अवगन्तुं शक्नुमः? नद्याः शब्दविषये वदति वा, तन्द्री शब्दविषये वदति वा, काकशब्दे विषये अथवा उच्चारणध्वनिविषये वदति वा इति तत्र प्रकरणं विना विशेष अवस्थान असम्भवेन शब्दानुशासने अस्मिन् शास्त्रे तथा शब्दानुशासनरूपम् अस्मिन् शास्त्रे नदीघोषादीनामपि अनुशासनप्रसङ्गः भवितुमर्हति। अर्थात् अस्मिन् शास्त्रे नदीघोष सर्वं शब्दमस्ति, तर्हि अस्माभिः इदानीं निश्चेतव्यमस्ति। किं निश्चेतव्यमस्ति? अत्र प्रतिपादितः शब्दः नाम किं नास्ति? अत्र प्रतिपादितः शब्दः नाम ध्वनिव्यङ्ग्यमस्ति। अत्र प्रतिपादितः शब्दः नदीनां रवः वा काकानां ध्वनिः वा तादृशशब्दाः न भवन्ति। अत्र प्रतिपादितः शब्दः नाम किमस्ति? ध्वनिव्यङ्ग्यम् इति अस्ति। तर्हि तं प्रतिपादयितुं, तं शब्दविशेषं प्रतिपादयितुम् अत्र अस्माकं व्याकरणशब्दे व्याकरणशास्त्रे केषां शब्दानां साधुत्वम् अनुशासनं नाम साधुत्वं, केषां शब्दानाम् अनुशासनं वयं कर्तुम् आरभामहे इति तत्र इदानीं वक्तुम् आरभते। तर्हि शब्दानां भेदद्वयम् इति विषयम् आधारीकृत्य तत्र अग्रे प्रतिपादनं भवति। तर्हि तत्र एवमस्ति, तस्य कृते पश्यतु, शब्दः एकप्रकारेण सामान्यरूपेण शब्दानां द्विविधत्वम्, अत्र विवरणं भिन्नद्वैविध्यमस्ति। अर्थात् अस्यां कारिकायां द्वौ शब्दौ विद्युच्यते तद् भिन्नं, परन्तु सामान्यतः लोके शब्दानां विषये प्रकारद्वयम् उच्यते। एकः शब्दः उपादानशब्दः इति, अपरः शब्दः अनुपादानशब्दः इति। अर्थात् उपादानशब्दः अनुपादानशब्दः। उपादानशब्दम् इत्युक्ते मनुष्याणां यदा अस्माकं प्रसिद्धे श्रोत्रेन्द्रियग्राह्यं मनुष्यैः यत् प्रयुज्यते सः शब्दः उपादानशब्दः इति उच्यते।
पशुपक्षीणां ध्वनिः, मणिनूपुरादीनां ध्वनिः, वीणामृदङ्गादीनां ध्वनिः, एते सर्वे ध्वनयः शब्दाः अनुपादान शब्द इति उच्यते। अनुपादान शब्दाः एते, ते अनुपादान शब्दाः। तर्हि यदा महाभाष्ये शब्द अथ गौर इत्यत्र क शब्दः इति तत्र प्रश्नः स्मरन्ति। येन उच्चारितेन सहस्नालाङ्कूल ककुत घुर विषाणिनां संप्रत्ययो जायते स शब्दः इति महाभाष्यकारः पस्पशान्निके किं वदति? येन उच्चारितेन सहस्नालाङ्कूल ककुत घुर विषाणिनां संप्रत्ययो ज्ञायते, ज्ञानं भवति इत्यर्थः। येन शब्देन उच्चारितेन इति सः शब्दः इति, सः शब्दः अस्ति मानवानाम् उच्चारणं शब्दः। तत्र एकं तदस्ति, मानवानां यद् मनुष्याणां यः उच्चारणकाले यः ध्वनिः भवति स शब्दः। अपरमपि तत्र अस्ति, शब्दस्य अपरः अपि प्रयोगः अस्ति। कोऽपि कुत्रचित् बहु कोलाहलं करोति अथवा किमपि बर्तन् इत्यादिकं कुत्रचित्, इदानीं भवन्तः वर्गे उपविष्टाः, कदाचित् भवतः गृहे अन्ये जनाः किमपि कार्यं कुर्वन्तः स्युः, तर्हि तेषां हस्तात् किमपि पतितम् अथवा ते परस्परम् उच्चध्वनिना किमपि उक्तं, तर्हि भवन्तः किं मा शब्दं कार्षीः इति वदति। संस्कृतेन न वदति, भवन्तः मराठीभाषायां वदन्ति मा शब्दं कार्षीः इति। अर्थात् भवन्तः शब्दं मा कुर्वन्तु। तत्र शब्दः भिन्नः अस्ति। यदा कस्यापि पात्रं पतितं तदापि भवन्तः महोदय आवाज़ करू न का इति वदन्ति। तर्हि तत्रापि एकः ध्वनिशब्दः अस्ति खलु, तत्रापि भवन्तः प्रयोगम् एतदेव कुर्वन्ति, मा शब्दं कार्षीः, मा कुरु शब्दं, शब्दं मा कुरु इत्यादि प्रयोगम् उच्यते। इति ध्वनिं कुर्वन् एवम् उच्यते, तस्मात् ध्वनिः शब्दः इति। तर्हि एतेन वाक्येन नूपुरादीनां तादृशानां ध्वनिः अत्र एतदपि शब्दरूपेण एव स्वीक्रियते। तत्रापि वयं शब्द एव वदामः न, तत्र भिन्नः शब्दः नास्ति अस्माकं हस्ते। पात्राणि पतितानि अथवा किमपि जातम् अथवा नूपुराणां ध्वनिः जातः अथवा किमपि भवति, तत्रापि वयं शब्दं मा कुरु इत्येव वदामः। तर्हि अत्रापि शब्दः तत्रापि शब्दः, शब्दः इति उभयत्रापि शब्दप्रयोगः भवति। तेन कारणेन अस्माभिः एतस्य किञ्चित् भागद्वयं करणीयं। तर्हि ये शब्दाः वयं अर्थानाम् अवगमनाय वयं प्रयुज्महे ते शब्दाः उपादानशब्दाः। ये शब्दाः केवलं ध्वनिः भवति, तत्र कोऽपि अर्थः न भवति, नदीनां कळकळारवः वा भवतु, पशुपक्षीणां रवः वा यत्किमपि तत्र चलति तत्सर्वं, पात्राणि पतन्ति तस्य ध्वनिः वा भवतु, एतत् सर्वम् अनुपादानशब्दः इति तस्मिन् केटेगरी मध्ये भवति। तर्हि अस्माकं चर्चायाः विषयः उपादानशब्दः अस्ति। अस्माकं चर्चायाः विषयः उपादानशब्दः अस्ति, अन्यत् नास्ति। कारणम् अन्यः विषयः अस्माकं चर्चायाः विषयः नास्ति। इदानीम् उपादानविषयः इति अस्माकं चर्चायाः विषयः। तर्हि तस्मिन् विषये अग्रे इदानीं तत्र किं किम् अस्ति इति विषये तत्र अग्रे प्रतिपादनं भवति। तदेव इदानीम् अग्रिमः अस्माकं विषयः। तत्र पश्यामः वयं तत्र। तर्हि उपादानविषयः अस्ति, उपादानशब्दाः इति विषये वयम् उपादानशब्दस्य तत्र भेदद्वयम्, उपादानशब्देषु द्वौ शब्दौ इति। उपादानशब्दानां विषये अस्माकं चर्चा। उपादानशब्देषु तत्र कथं प्रकारः भवति, कथं तस्य स्वभावः इत्यादि विषये वयम् इदानीं चर्चां कुर्मः। एतत् 44 कारिकातः आरभ्य अग्रे। तत्र प्रथमा कारिका अस्मिन् विषये, इतः वाक्यपदीयस्य मूलभूतशास्त्रस्य आरम्भः। इतः मूलभूतस्य शास्त्रस्य आरम्भः।
द्वा उपा वयं पठामि भवन्तः अपि पठन्तु अनन्तरं वयम् अग्रे द्वावुपादानशब्देषु द्वा उपादानशब्देषु उपादानशब्देषु शब्दौ शब्दविदो विदुः शब्दौ शब्दविदो शब्दविदो विदुः एको निमित्तं शब्दानाम् एको निमित्तं शब्दानाम् अपरो अर्थे प्रयुज्यते अपरो अर्थे प्रयुज्यते पुनरेकवारं द्वावुपादानशब्देषु द्वावुपादानशब्देषु शब्दौ शब्दविदो विदुः शब्दौ शब्दविदो विदुः एको निमित्तं शब्दानाम् एको निमित्तं शब्दानाम् अपरो अर्थे प्रयुज्यते अपरो अर्थे प्रयुज्यते अस्तु उपादानम् इति शब्दः अत्र दत्तः अस्ति उपादानशब्देषु उपादानम् इत्यस्य स्वीकारः इत्यर्थः स्वीकृतः इत्यर्थः अनुपादानशब्दस्य अस्वीकृत इत्यर्थः तर्हि उपादानशब्दाः इत्युक्ते स्वीकृतशब्दाः अनुपादानशब्दाः इत्युक्ते अस्वीकृतशब्दाः एतदनुसारं व्याकरणप्रक्रियानुसारं स्वीकृताः मनुष्यैः उच्चारिताः शब्दाः उपादानशब्दाः व्याकरणकार्यं यत्र नास्ति तादृश नदीनाम् इत्यादि ध्वनयः एते सर्वे भवन्ति ते अनुपादानशब्दाः इति अस्माकं भेदः तत्र पुनः उपादानशब्दाः इति प्रथम कैटेगरी उपादानशब्दानां तत्र किमस्ति द्विप्रकारः द्वौ भेदौ तर्हि स्वीकृतशब्दाः अथवा व्याकरणस्य प्रक्रिया यत्र भवति तादृशाः शब्दाः ते द्विविधाः ते शब्दाः द्विविधाः तदेव द्वौ उपादानशब्देषु शब्दौ शब्दविदो विदुः इति अस्ति शब्दविदो विदुः इति अस्ति तत्र विषयः तत्र पदच्छेदं पश्यामः तत्र किं किम् अस्ति पदच्छेदं तत्र पश्यामः चेत् तत्र प्रथमं द्वौ तदनन्तरम् उपादानशब्देषु शब्दौ शब्दविदो विदुः शब्दविदः विदुः एको निमित्तं शब्दानाम् एको निमित्तम् एकः निमित्तं शब्दानाम् अपरः अर्थे प्रयुज्यते अपरः अर्थे प्रयुज्यते इति अस्ति तत्र एवमस्ति तत्र पश्यामः वयं विदुः इति क्रियापदमस्ति विदुः विदुः इत्युक्ते कः अर्थः विदुः इत्युक्ते अवगच्छन्ति विदन्ति इत्यर्थः विदुः इति विदधातोः लट्लकारस्य रूपमस्ति वेद वित्तः विदुः इति बहुवचनं वयं वदामः न सूत्रं सूत्रविदो विदुः भाष्यं भाष्यविदो विदुः विदुः इति शब्दं श्रुत्वा कदाचित् तद् लिट्लकारः इव भासते परन्तु तथा नास्ति वर्तमानकाल विदधातोः लट्लकारस्य प्रथमपुरुष बहुवचनमस्ति तत्र वेद वेत्ति इति वेद इत्यपि शब्दः अस्ति वेत्ति इति शब्दः अस्ति वेद विदतुः विदुः इति अस्ति वेद विदतुः विदुः विदुः इत्युक्ते विदन्ति जानन्ति इत्यर्थः अवगच्छन्ति इत्यर्थः शब्दविदः इति शब्दशास्त्रपण्डिताः इत्यर्थः शब्दशास्त्रपण्डिताः
अवगच्छन्ति जानन्ति इत्यर्थः। तस्मिन् विषये किं जानन्ति? उपादानशब्देषु अर्थात् मनुष्यवाक् रूपेषु शब्देषु उपादीयते स्वरूपे अध्यारोप्यते अर्थरूपतां विहाय स्वरूपमिव आपाद्यते अर्थः येन इति उपादानः इति तत्र विवरणं दत्तमस्ति। उपादीयते प्रयुज्यते। उपादानशब्देषु द्वौ शब्दौ स्तः इति। उपादानशब्देषु द्विप्रकारकः शब्दः, द्वौ शब्दौ स्तः इति शब्दविदो विदुः, शब्दशास्त्रपण्डिताः जानन्ति। द्वौ शब्दौ स्तः इति अस्माभिः किं करणीयम्? अध्याहारः करणीयः। द्वौ शब्दौ स्तः तत्र नास्ति, ब्राकेट् मध्ये कथं भवति? द्वौ शब्दौ स्तः इति। के व्यङ्ग्य व्यञ्जकरूपौ शब्दौ इत्यर्थः। द्वौ इत्युक्ते कीदृशौ शब्दौ? व्यङ्ग्य व्यञ्जकरूपौ शब्दौ इत्यर्थः। तयोः एकः अर्थात् द्वौ शब्दौ स्तः इति उक्तं, द्वौ शब्दौ स्तः इति उक्तं। तयोः इति अस्माभिः अध्याहर्तव्यम्। अतः पूर्वोक्त द्वौ शब्दौ तयोर्मध्ये एकः शब्दानां निमित्तम्, अर्थात् एकः शब्दः उपादानशब्दः कस्य निमित्तं? शब्दानां निमित्तम्। अत्र शब्दस्य अर्थः वैखरी शब्दः, ध्वनिरूपः वैखरी शब्दः इति अत्र तत्र उपादानशब्देषु द्वौ शब्दौ स्तः इति। तत्र एकः शब्दानां निमित्तं। कस्य शब्दानां निमित्तं? ध्वनिरूपाणां वैखरी शब्दानां। तस्य वैखरी शब्दस्य किमस्ति? निमित्तमस्ति एकः शब्दः, अर्थात् उपादानशब्दः द्वौ स्तः इति वैयाकरणाः जानन्ति। तयोः एकः शब्दानां निमित्तं। तत्र अत्यन्तं विवरणम् आवश्यकम्, अन्यथा भवन्तः अवगन्तुं न शक्नुवन्ति। तत्र शब्दानां निमित्तम् इति प्रथमः एकः शब्दानां निमित्तम् इत्युक्ते वैखरीरूपाणां शब्दानां ध्वनिरूपमस्ति। तद् ध्वनिरूपमस्ति। वैखरी इत्युक्ते ध्वनि अस्ति। वैखरी इति ध्वनि अस्ति। ध्वनि नाम इदानीं यदहं वदन्नस्मि भवन्तः शृण्वन्तः सन्ति, एकः सः निमित्तमस्ति, शब्दानां निमित्तम्। अपरः अपि शब्दः अस्ति। तत् किमस्ति? तद् यद् वयम् उच्चारणं कुर्मः सः। पश्यतु किमस्ति? एकं तु वैखरी शब्दस्य उच्चारणस्य कारणं, निमित्तं। द्वितीयः शब्दः अर्थबोधनाय वयं यस्य शब्दस्य उच्चारणं कुर्मः सः शब्दः। एतदेव वस्तुतः स्फोटः ध्वनिः इत्युच्यते। तस्य विवरणम् अहं करिष्यामि। इदानीं शब्दद्वयम् इति उक्तम्। एकं शब्दानां अर्थबोधनाय वयम् उच्चारणं कुर्मः सः शब्दः। तत्र इदानीं वयं पश्यामः, श्रुतिरूपेण नाम श्रवणरूपेण यस्य शब्दस्य उच्चारणं कुर्मः तस्य कश्चन आधारः भवति। आधारं विना अहं किमपि वक्तुं न शक्नोमि। यत्किमपि अहम् इदानीं वदन्नस्मि, वाक्यपदीयस्य विवरणं कुर्वन्नस्मि, तर्हि तस्य
तस्य उच्चारणाय यः अहं वक्ता अस्मि अत्र इदानीम् अहं वक्ता अस्मि मम बुद्धौ कश्चन शब्दाकारः अस्ति मम बुद्धौ यः शब्दाकारः अस्ति सः शब्दाकारः किं भवति श्रुतिरूपं प्राप्य किं भवति अर्थ अवगमनाय श्रोतुः श्रवणपदम् आयाति प्रोसेस् पश्यतु कथं भवति यः वक्ता तस्य अन्तः तस्य बुद्धौ कश्चन शब्दाकारः भवति स शब्दाकारः वक्तुः आग्रहानुसारम् इच्छानुसारं श्रुतिरूपं प्राप्य अर्थात वैखरी श्रुतिरूपं प्राप्य नाम वैखरी रूपं प्राप्य कुत्र गच्छति श्रोता श्रवणपदं प्राप्य तत्र श्रवणपदं गच्छति इति तावत्पर्यन्तं वयम् इदानीं स्वीकुर्मः तदेक प्रोसेस् अभवत् अर्थात् वक्ता स्वबुद्धौ यः शब्दाकारः भवति तस्य शब्दाकारस्य श्रुतिरूपेण उच्चारणं करोति तत्तु श्रोतुः श्रवणपदं प्रति गच्छति तर्हि इदानीं सः उच्चारणं कृतवान् खलु तत्र कश्चन शब्दः उत्पादितः खलु तेषां शब्दानां निमित्तं तत् कस्य आधारेण सः ते शब्दाः उच्चारिताः केषाम् आधारेण ते शब्दाः यदा उदाहरणम् अहम् इदानीं केचन शब्दाः उक्ताः तत् कार्यमस्ति इति उच्चारणानन्तरं तत् नश्यति मम उच्चारणानन्तरं ते शब्दाः नष्टाः तेन कारणेन स्पष्टमस्ति तत् कार्यं परन्तु कार्यं भवति चेत् तस्य निश्चितरूपेण किमपि कारणमपि भवति यदि कार्यमस्ति तस्य निमित्तं निश्चयेन भवति निमित्तेन विना तद् न भवति निमित्तेन नैमित्तिकं भवति निमित्तं विना नैमित्तिकं न भवति मम वैखरी प्रयोक्ता यद् उच्चारणं करोति तस्य कृते कोऽपि शब्द किमपि निमित्तं स्यात् तद् निमित्तं किमुच्यते तद् वस्तुतः प्रथमं निमित्तं सः एकः शब्दः तदेव एको निमित्तं शब्दानाम् इति एको निमित्तं शब्दानाम् अर्थात उच्चारितानां वैखरीरूपाणां शब्दानां वैखरी स्वरूपस्य निमित्तम् इत्यर्थः तत् कथं भवति तस्य स्वरूपं किं स्यात् तस्मिन् विषये सर्वं वयं चर्चां कुर्मः तत्र एकः शब्दः एषः निमित्तं कस्य निमित्तं वैखर्याः निमित्तम् इति एकः द्वौ उपादानशब्देषु इति उक्तम् उपादानशब्देषु द्वौ शब्दौ स्तः तर्हि एकः शब्दः नाम निमित्तं निमित्तशब्दः वयम् एतस्य अग्रे वयं वदामः स्फोटः इति उच्यते तत् स एव वस्तुतः स्फोटः अग्रे स्फोटः इति शब्दः इति स्फोटः इति अग्रे वयं तस्य नामकरणं कुर्मः इदानीम् अपरः शब्दः किमस्ति शब्दः अर्थे प्रयुज्यते अपरः शब्दः अर्थे प्रयुज्यते इति उक्तम् अर्थे प्रयुज्यते इत्युक्ते किमस्ति अर्थे प्रयुज्यते इत्युक्ते अर्थबोधनाय अर्थबोधन इच्छया यः कोऽपि शब्दः उच्चारितः भवति श्रोतेन्द्रियेण ग्रहणयोग्यः भवति वैखरीरूपः शब्दः अपरः अर्थात् एकं तु वैखरीरूपस्य निमित्तम् एकः शब्दः
अपरं तु वैखरीरूपः द्वितीयः शब्दः। यथा यः शृणोति तस्य शब्दः गच्छति शब्दः। इदानीम् अहमत्र उच्चारणं करोमि, भवन्तः एतेन यन्त्रेण द्वारा भवतः समीपपर्यन्तं यः मम ध्वनिः आयाति सः मम वैखरी। तद् वैखरी। वैखर्याः उच्चारणाय यत् निमित्तं मम अन्तः अस्ति सः अपरः शब्दः। तर्हि शब्दद्वयम् अभवत्। किं किमस्ति? एकमस्ति व्यङ्ग्यम्, अपरमस्ति व्यञ्जकम्। व्यङ्ग्यं व्यञ्जकम् इति अस्ति द्वयम्। व्यञ्जयामि अहं। केन व्यञ्जयामि? वैखर्या। तेन कारणेन वैखरी व्यञ्जकमस्ति। परन्तु व्यञ्जकं कदा भवति? यत्किमपि व्यङ्ग्यम् अस्ति तदेव व्यञ्जकस्य कार्यं भवति। यदि व्यङ्ग्यं किमपि नास्ति तर्हि व्यञ्जकेन किं कार्यं? यत्किमपि व्यङ्ग्यम् अस्ति तदेव व्यञ्जकं भवति न। यदा भवतां हस्ते किमपि अस्ति तदेव दर्शयितुं शक्नोति। यदि नास्ति तर्हि किं दर्शयति इति अस्ति। तर्हि तत्र किमस्ति? अर्थात् एवमस्ति, एकं तु अर्थबोधन इच्छया यस्य कस्यापि शब्दस्य वयम् उच्चारणं कुर्मः तस्य निमित्तम् एकः शब्दः, यस्य शब्दस्य उच्चारणं कुर्मः सः अपरः शब्दः। यदि निमित्तरूपशब्दः भिन्नः, वैखरीरूपः शब्दः भिन्नः। इदानीं वयं पश्यामः, वक्ता तस्य बुद्धौ क्रमरहितरूपेण तिष्ठति विचारः। यदा मम मनसि एकैकवाक्यम् एवं क्रमशः तु नास्ति, मम मनसि विषयः आशयरूपेण तिष्ठति। कोऽपि वा वक्ता भवतु, किम् अस्माकं मनसि हृदये एकैकं वाक्यम् एवमेव फिक्स् कृत्वा स्थापितं नास्ति, तद् अक्रमरूपेण तिष्ठति, तत्र क्रमः नास्ति। तद् केवलं यदा अवसरः भवति, अभिव्यञ्जनं करणीयम् इति भवति, तथा वयं किं कुर्मः? तत्र वयम् उच्चारणं कारयामः। यदा उच्चारणसमये वयं येषां शब्दानाम् उच्चारणं कुर्मः तत्र वस्तुतः अर्थः नास्ति। ऊहे अर्थः नास्ति। यदा उदाहरणं